वन्दे वाञ्छितलाभाय चन्द्रार्थकृतशेखरां वृषारूढां सूलधरां शैलपुत्रीं यशस्विनीं दधानाकरपद्माभ्याम् अक्षमालाकमण्डला देवी प्रसीदतु मयी ब्रह्मचारिण्यनुत्तमा पिण्डजप्रवरारूढा चण्डगोपाश्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता सुरासम्पूर्णकलशं रुदिराप्लुतमेव च ददानाहस्तपद्माभ्यां कूष्माण्डा सुभदास्तु मे सिंहासनगता नित्यं पद्माश्रितकरद्वया सुभदास्तु सदा देवी स्कन्दमाता यशस्विनी चन्द्रहासोज्ज्वलकरा शार्दूलावरवाहना कात्यायनी शुभं दद्यात् देवी दानवघातिनी एकवेनी जपाकर्णा पुरा स्थिता लम्बोष्टीकर्णिकाकर्णी तैलाभ्यक्तशरीरिणी वामपादोल्लसल्लोहा लताकण्टकभूषणा वर्दनामूध्वजा कृष्णा कालरात्रिर्भयङ्करी श्वेते वृषे समारूढा श्वेताम्बरधरा सुचिः महागौरी शुभं दद्यात् महादेवप्रमोददा सिद्धगन्धर्वयक्षाद्वैरसुरैरमरैरपि सेव्यमाना सदा भूयासिद्धदा सिद्धिदायिनी